अथ श्रीमदाञ्जनेयभुजङ्गप्रयातस्तोत्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं। निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् ॐ नमो हनुमते आवेशे आवेशे स्वाहा ॐ हों हनुमते रुद्रात्मकाय हूं फट् स्वाहा ॐ ऐं ह्रीं हनुमते श्रीरामधूताय स्वाहा ॐ ह्रीं हरिमर्कटमर्कटाय हरी स्वाहा अथ स्तोत्रम् प्रपन्नानुरागं प्रभा काञ्चनाभं जगद्वीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं ऋणोद्यद्विभूतिं भजे वायुपुत्रं पवित्रात्ममित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभीलनादं क्षितिक्षिप्रपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गम् वियद्व्याप्तकेशं भुजाश्लेषिताश्मं जयश्रीसमेतं भजे रामधूतं चलद्भातघातं भ्रमच्छक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे जाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे घनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनोमन्तमीडे कनद्रत्नर्जम्भारिदम्भोलिधारं कनद्धन्तनिर्धूतकालोऽग्रदन्तम् पादाघातभीटाब्धिभूतादिवासं रणोक्षिणि भजे पिङ्गलाक्षं महागर्भपीडां महोत्पातपीडां महारोगपीडां महातीवरपीडां परत्याश्रुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियो यः सुधा सिन्धोमुल्लङ्घ्यनाथोऽग्रदीप्तः सुधाचौषधिस्ताः प्रगुप्तः प्रभावं क्षणद्रोणशैलस्य सारेण सेतुम् विनाभो भो स्वयं कसमर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्कां विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनीन्द्रं विलङ्घ्यो रमानाथ रामः क्षमानाथ रामः अशोकेन शोकं विहाय प्रहर्षम्, वनान्तर्गनं जीवनं दानवानं विपाट्यप्रहर्षाथनोमत्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिम् कुरु मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतमर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते, नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषे पिवा चार्धरात्रेभ्यमर्त्यः पठन्नश्नतोऽपि प्रमुक्तागजालं सदा सर्वदा रामभक्तिं प्रियाति इति श्रीमदाञ्जनेयभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्